स्वयं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं प्रसन्नात्मानि मायया बहिरिनोद्भूतं यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरमूर्तये नमः दं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रनेत्रीकृतम् मायावीव विजृम्भयत्यपि मायायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः नानाचिद्रघटोदरस्थितिमहादिपप्रभास्वरं ज्ञानं यस्मतु चक्षुरादिकरणद्वारा बहिःसन्दते जानामीति दमेव भातं मनुभातेदसमस्तं जग तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणा मूक्तये नमः देहं प्राणमपीन्द्रयाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्दजडोपमास्त्वहमित भ्रान्तावृशं वादिना मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः राघुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादिना तन्मात्रकरुणोपसंहरणतो यो भूत् पुमान् जागृत्स्वाप्नमिति प्रबोधनमये प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्तान्वपि व्यावृत्ता स्वसुनुर्तमाननुभमित्यम् तस्पुरे सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः विश्वं पश्यति कार्यकारणतया स्वस्वामीसम्बन्धत शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रतिवाय एष पुरुषो मया परिभ्रामिता सस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः भूरम्भां महानादो निलोम्बरमहानाधोहिमां सुपुमा चराचरात्मकमितं यस्त्वैव मूर्चाष्टकं नान्यत्किञ्चन विद्यते विमश्रुतां यस्मात् परस्माद्विभो विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः सर्वा तत्त्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणा तद्धाद्ध

वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्चेददक्षं नमामि चित्रं वटतरुर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशया ॐ नम प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां भिषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः मौनव्याख्या प्रकटित परब्रह्मतत्त्वं जुवानं वरिष्ठां ते वसदृष्टिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपं स्वात्मा रामम् मुदितवदनं <moodita> दक्षिणा <vadanam dachina murtimiede> <imitation> श्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं प्रसन्नात्मानि मायया बहिरिनोद्भूतं यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरमूर्तये नमः दं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्पं पुना मायाकल्पितदेशकालकलना वैचित्रनेत्रीकृतं मायावीव विजृम्भयत्यपि मायायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः नानाचिद्रघटोदरस्थितिमहादीपप्रभास्वरं ज्ञानं यस्मतु चक्षुरादिकरणद्वारा बहिःसन्दते जानामीति दमेव भातं मनुभाचेदसमस्तं जग तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः देहं प्राणमपीन्द्रयाण्यपि चलां बुद्धिं च शून्यं विदु स्त्रीबालान्दजडोपमास्त्वहमित भ्रान्तावृशं वादिना मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः राघुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादिना तन्मात्रकरुणोपसंहरणतो यो भूत्सुषुप्तपुमान् स्वाप्नमिति प्रबोधनमये यप्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये नमः बाल्यादिष्वपि जाग्रदादिषु

तस्पुरे सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः विश्वं पश्यति कार्यकारणतया सम्बन्धता शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रतिवाय एष पुरुषो मया परिभ्रामिता सस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये नमः भूरम्भां शनलो निलोम्बरमहानाधोहिमां सुपुमा चराचरात्मकमितं यस्त्वैव मूर्चाष्टकं नान्यत्किञ्चन विद्यते विमसृतां यस्मात् परस्माद्विभो विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नमः सर्वा तत्त्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणा तद्धार्ध

वट समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशम् दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरुर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशया ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः मौनव्याख्या परब्रह्मतत्त्वं युवानं वरिष्ठां ते वसदृष्टिगणैरावृतं